ॐ अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव एतन्नामाष्टकं शुभं। त्रिसन्ध्यं यः पठेन्नित्यं पापं तस्य न विद्यते। शत्रुसैन्यं क्षयं याति दुःस्वप्नः सुस्वप्नो भवेत्। गङ्गायां मरणं चैव दृढा भक्तिश्च केशवे। ब्रह्मविद्याप्रबोधश्च तस्मान्नित्यं पठेन्नरः। इति श्रीब्रह्मपुराणे श्रीविष्णोर्नामाष्टकस्तोत्रं समाप्तम्।